哦。Oh. श्रीकृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता चतुर्थोऽध्यायः ज्ञानयोगः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवान् अहमव्ययम् विभस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् इमं विदुः सकाले नेह महता योगो नष्टः परन्तपा स वायम् मया ते प्रोक्त प्रोक्तपुरातनः भक्तोऽसि मे सखा चेति रहस्यम् एतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्मा परं जन्म विभस्वतः कथमेतत् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाचा बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं परं तपः सजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्यागानिर्भवति भारत अप्युत्थानामधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूना च दुष्कृतां धर्मसंस्थापनाद्धाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा पुनर्जन्मा नैति मामेति पीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यम् ते तान् तथैव भजाम्यहम् मम मत्मानुवर्तन्ते मनुष्यापाद्य सर्वसः काङ्क्षतः कर्मणां सिद्धिम् यजन्ता इह देवता क्षिप्रं हिमानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वण्यं मया सृष्टं गुणकर्मा विभागसः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले सृहा इति मां यो कर्मभिन्न स बध्यते एवम् ज्ञात्वा कृतं कर्म पूर्वैरभिमुक्षुभिः कुरु कर्मैव सस्मा पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत् तै कर्म प्रवक्षामि यत् ज्ञात्वा मोक्षसे सुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्या कर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु युक्त कृष्ण कर्म कृत यस्य सर्वे समारम्भाम सङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणा तमाहुः पण्डितम् त्यक्त्वा नित्यतृप्तो निराश्रयः कर्मण्याभिः प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशिर्यतचित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानवस्थितचेतसः यज्ञायाचरतः कर्म समग्रम् प्रविलीयते ब्रह्मार्पणम् ब्रह्म ब्रेंगा हविः ब्रह्माग्नौ ब्रह्मणा कुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपाजुति स्तोत्रादीन् इन्द्रियाण्ये संयमाग्नीषु जुह्वती शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वेन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नो जुह्वाति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तदा परे स्वाध्याया ज्ञानयज्ञश्च यतयः संसित व्रताः अपाने जुह्वाति प्राणं प्राणे पानं तथा परे प्राणापानागतिर् रुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्ठामृतभुजो याति ब्रह्मा सनातनं नायं कुतो न्यक् कुरु सत्तमा एवं बहुविधा यज्ञा पितता ब्रह्मणो मुखे कर्मजान् विद्युतान् सर्वान् एवं ज्ञात्वा मि मोक्षसे श्रेयान् द्रव्या मया यज्ञानप सर्वं किलं पाद ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ज्ञानं ज्ञानिना सत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डवा येन भूतान्यशेषेण द्रक्षसात्या मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानाप्लवेनैव रुजिनं संकरिष्यति यथेधांसि समितोऽग्नि भस्मसात्कुरुतेर्जुना ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत् स्वयं योगसंसिद्ध कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिं न चिरेणाधिगच्छति छद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंन्यस्तकर्माणि ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न स्कर्माणि निबध्नम् ज्या तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानसिनात्मनः चित्त्वेन संशयं योगम् भारत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नामा चतुर्थ्योऽध्यायः सर्वं श्रीकृष्णार्पणमस्तु